अस्तु, नमः सर्वेभ्यः, शुभ मध्याह्नः। नमः सर्वेभ्यः। नमस्कारः महोदये। प्रारम्भं कुर्मः वा? आम् आम् महोदये। अद्य ऐक्यमन्त्रं पठामः। सन्ध्या भगिनी PDF शेर् करोति वा? यं वैदिका मन्त्रदृशः पुराणाः, तदस्ति। एकनिमिषम्, कुत्र अस्ति अहं पश्यामि। PDF मध्ये खलु? आमाम्, अस्ति वा? हा, एकनिमिषम्। अस्तु, सर्वे कथं सन्ति भगिनी? होस्ट। आम्, अहं सम्यक् अस्मि। उत्तमम्। भवान् कथमस्ति? भवती कथमस्ति? अहमपि सम्यक् अस्मि, धन्यवादः। धन्यवादः। एतदेव ऐक्यमन्त्रम्, एकात्मता मन्त्रः इति अस्य नाम। इदानीं पठामः। यं वैदिका मन्त्रदृशः पुराणाः इन्द्रं यमं मातरिश्वानमाहुः वेदान्तिनो निर्वचनीयमेकं यं ब्रह्मशब्देन विनिर्दिशन्ति शैवायमीशं शिव इत्यवोचन् यं वैष्णवा विष्णुरिति स्तुवन्ति बुद्धस्तथार्हन्निति बौद्धजैनाः सश्रीयकालेति च सिक्खसन्तः शास्तेति केचित् प्रकृतिः कुमारः स्वामीति मातेति पितेति भक्त्या यं प्रार्थयन्ते जगदीशितारं स एक एव प्रभुरद्वितीयः। अस्तु, सर्वेभ्यः शुभ मध्याह्नः, स्वागतम्। अस्तु भगिनी, शुभ मध्याह्नः। केऽपि वक्तुं शक्नुवन्ति वा? तुमुन् उपयुज्य इदानीम् अहम् एकम् उदाहरणं वदामि, भवन्तः सर्वे अपि प्रयत्नं कुर्वन्तु। अहं गृहं गत्वा खादामि, अहं क्रीडितुं क्रीडाङ्गणं गच्छामि, अहं क्रीडाङ्गणं गत्वा क्रीडामि, अहं क्रीडितुं क्रीडाङ्गणं गच्छामि। अस्तु, अहं पठित्वा विद्यालयं गच्छामि। उत्तमं। पठितुं विद्यालयं गच्छामि। अहं खादित्वा पुस्तकं पठामि। अहं पुस्तकं पठितुं वदतु। अहम् उपाहारं खादितुं शालां गच्छामि। शालां गत्वा अहम् उपाहारं खादामि। उत्तमं, बहु उत्तमम्। अहम् आपणं गत्वा मन्दिरं गच्छामि। अहं वस्तूनि क्रेतुम् आपणं गच्छामि। उत्तमं। देवालयं गच्छामि। उत्तमम्। अहं देवम् अर्चितं पुष्पाणि नयामि। उत्तमम्। अस्तु, अग्रे गच्छामः वा? कोऽपि संशयः अस्ति वा? न। अस्तु, अग्रे गच्छामः। सन्ध्या भगिनी। मैम
Sorry, ma'am. Shaknomi, I didn't understand completely. Astu. Where do you use it? अस्तु अहं संस्कृतेन वक्तुं शक्नोमि अहं Okay. पाकं कर्तुं शक्नोमि अहम् इदानीं मराठी पाठयतु इति भवती मां पृच्छति तर्हि अहं किं वदामि अहं मराठी पाठयितुं न शक्नोमि Okay. अहं केवलं तेलुगु भाषाम् आङ्ग्लभाषां संस्कृतभाषाम् एव जानामि अतः न शक्नोमि Okay. कर्तुं न शक्नोमि अहं PT उषा इव धावितुं न शक्नोमि धावितुं न शक्नोमि अहं MS सुब्बलक्ष्मी इव गातुं न शक्नोमि Okay, ma'am. Understood. एकं संशयं एकः आचार्य वदतु यदि तदा एवं तदा यदा तदा एवं यदा तर्हि यदि तर्हि व्हाट इज द डिफरेंस अस्तु यदि वृष्टिः अस्ति छत्रं नयतु यदि वृष्टिः अस्ति छत्रं नयतु यदा वृष्टिः भवति तदा अहं छत्रं नयामि यदा परीक्षा अस्ति अहं पठामि तदा अहं पठामि यदा परीक्षा अस्ति तदा पठामि यदि पठामि तर्हि उत्तम अंकान् प्राप्नोमि यदा पिपासा अस्ति तदा कूपखननं करोमि यदि पिपासा अस्ति तर्हि जलं पिबामि यदा पिपासा भवति तदा अहं कूपखननं करोमि अवगतम् उत्तमम् यदा जिज्ञासा अस्ति तदा अहं शास्त्रं पठितुम् इच्छामि उत्तमम् उत्तमम् इदानीम् अग्रे गच्छामः वा केपि संशयाः सन्ति वा इतोपि अस्ति वा अस्तु अग्रे अन्तः बहिः बालिका अन्तः अस्ति अत्र बालिका बहिः अस्ति अत्र बालिका बहिः अस्ति अत्र बालिका अन्तः अस्ति अत्र बालकः बहिः अस्ति बालकः बहिः अस्ति अत्र बालकः अन्तः अस्ति अन्तः अस्ति बहिः अन्तः पत्राणि एतद् पत्रम् इत्यपि वक्तुं शक्नुमः पर्णम् इत्यपि पर्णानि पर्णानि बहिः सन्ति पर्णानि अन्तः सन्ति पर्णानि अन्तः सन्ति पर्णानि बहिः सन्ति माता बहिः अस्ति माता बहिः अस्ति शिशवः अन्तः सन्ति शिशवः अस्तु बालकाः अन्तः सन्ति बालकाः अन्तः सन्ति अवगतं वा बहिः अत्र अन्तः किं के सन्ति अन्तः जङ्गमदूरवाणी अस्ति अन्तः पुस्तकम् अस्ति अन्तः उत्पीठिका अस्ति अन्तः आसन्दः अस्ति बहिः बहिः वृक्षाः सन्ति बहिः कार्यानम् अस्ति बहिः स्कूटर् यानम् अस्ति बहिः द्विचक्रिका अस्ति बहिः लोकयानम् अस्ति कोऽपि वदति वा अन्तः किमस्ति बहिः किमस्ति इति
अन्तः दूरदर्शिनी अस्ति, दूरदर्शनम् अस्ति, उत्तमं। दूरदर्शनम् अस्ति, बहिः द्विचक्रवाहनम् अस्ति। द्विचक्रिका अस्ति, ओके, द्विचक्रिका अस्ति, अन्तः दूरदर्शनम् अस्ति, उत्तमं। शान्ति महोदय। बालिका अस्ति, बालिका बहिः अस्ति। उत्तमं। भ्रमर महोदय। आचार्य, पाठशालाः अन्तः छात्रः अस्ति, पाठशाला बहिः प्लेग्रौण्ड् क्रीडाङ्गणम् अस्ति, क्रीडाङ्गणम्। पाठशालायाः बहिः क्रीडाङ्गणमस्ति, पाठशालायाः अन्तः प्रकोष्ठाः सन्ति अथवा छात्राः सन्ति, अध्यापिकाः सन्ति। अस्तु। अन्तः उत्पीठिका अस्ति, बहिः कूपम् अस्ति। कूपः अस्ति, उत्तमं। कूपः। गृहान्तरे खादामि, बहिः क्रीडामि। उत्तमं। हीमा महोदय। पाठशालाः अन्तः बालकः सन्ति, पाठशालाः बहिः बालिकाः सन्ति। पाठशालायाः बहिः, पाठशालायाः बहिः। यदि अध्यापिका नास्ति चेत् कक्षायाः अन्तः कोलाहलं भवति। उत्तमम्, उत्तमं, बहु उत्तमं। नेहा महोदय वदतु। अन्तः शान्ति अस्ति, बहिः नै, अन्तः सुरक्षा अस्ति, बहिः कोविडस्य भय अस्ति। उत्तमं। बहिः कोविड् अस्ति, अन्तः रक्षणम् अस्ति अथवा अस्तु। माता अन्तः अस्ति, पिता बहिः अस्ति। उत्तमम्, उत्तमं। सनन्दं महोदय। मनसि अन्तः बहूनि विचाराः सन्ति, बहिः निर्गच्छितुं न शक्नोमि। बहिः वक्तुं न शक्नोमि, उत्तमं। बहिः न शक्नोमि। भगवत् महोदय। अहं गृहम् अन्तः अस्ति, बहिः पादरक्षणम् अस्ति। गृहात् बहिः, गृहस्य बहिः पादरक्षाः सन्ति, गृहस्य अन्तः भवान् अस्ति, उत्तमं। दीपा महोदये। गृहस्य अन्तः बालिका अस्ति, बहिः मार्जारः अस्ति। मातरः, अस्तु। माता अस्ति इति स्वीकरोतु। माता। बहिः मार्जारः अस्ति, केट्। मार्जारः अस्ति। सम्यक् वा? दोषः न। धन्यवादः। अस्तु। गणेश महोदय। विद्यालयः अन्तः बालिका अस्ति, विद्यालयः बहिः बालका अस्ति। विद्यालयस्य अन्तः बहिः, उत्तमं। श्रेया महोदय। गृहे अन्तः कपाटिका अस्ति, बहिः विडालः अस्ति। उत्तमं। गृहस्य अन्तः, उत्तमं। गीता हनुमन् महोदय। गृहस्य अन्तः पूजागृहम् अस्ति, पूजा बहिः वृक्षः अस्ति। उत्तमं, बहु उत्तमं। गीता महोदय। गीता महोदय। मनः अन्तः कोलाहलः अस्ति, बहिः शान्ति दृश्यति। उत्तमं, बहु उत्तमं। बहिः शान्ति अस्ति। स्यूतस्य अन्तः पुस्तकम् अस्ति, स्यूतस्य बहिः लेखनी अस्ति। उत्तमं, बहु उत्तमं। निवास महोदय। वदतु कृपया।
निवास महोदय अस्ति वा? अस्तु, चिन्ता नास्ति। शोभिता महोदये। गृहस्य अन्तः उत्पीठिका अस्ति, बहिः वृक्षः अस्ति। उत्तमं। सुधा महोदये। गृहस्य अन्तः आसन्दाः अस्ति। आसन्दाः सन्ति। आसन्दाः अस्ति। उत्तमं। बहिः पादरक्षणम् अस्ति। पादरक्षः अस्ति। पादरक्षा अस्ति। पादरक्षा अस्ति। उत्तमम्। अस्तु, अग्रे गच्छामः। अवगतं किल? अन्तः बहिः। इदानीं अत्र अवकरिका। तस्य नाम किम्? एषा का? अवकरिका। डस्टबिन्। अवकरिका रिक्ता। अवकरिका पूर्णा। अत्र वयं पठितवन्तः किल? एकः, एका, एकं तादृशं रिक्तः, रिक्ता, रिक्तं, पूर्णः, पूर्णा, पूर्णं तादृशं भवति। अवकरिका रिक्ता, अवकरिका पूर्णा। पुस्तकं रिक्तं, पुस्तकं पूर्णम्। इदानीं पश्यन्तु, एतत् किमस्ति? अस्तु, पत्रं। पत्रं पूर्णं, पत्रं रिक्तं, पत्रं रिक्तं, पत्रं पूर्णम् अस्ति। अनन्तरम् अत्र द्रोणी। द्रोणी रिक्ता अस्ति, द्रोणी पूर्णा अस्ति। चषकः। चषकः रिक्तः, चषकः पूर्णः। चषकः रिक्तः, चषकः पूर्णः अस्ति। एतत् किमस्ति? कण्डोलः। उत्तमं। कण्डोलः रिक्तः, कण्डोलः पूर्णः। कण्डोलः रिक्तः, कण्डोलः पूर्णः। पेटिका। धनपेटिका। धनपेटिका पूर्णः, पूर्णा। धनपेटिका रिक्ता। अस्तु, रिक्तं पूर्णं। पुस्तकं रिक्तं, पत्रं रिक्तं, चषकः रिक्तः, चषकः पूर्णः। अवकरिका रिक्ता, अवकरिका पूर्णा। अवगतं किल? रिक्ता पूर्णा, रिक्तः पूर्णः, रिक्तं पूर्णम्। अस्तु, अग्रे गच्छामः। इदानीं पश्यन्तु, माता परिवेशयति। माता अन्नं परिवेशयति प्रथमम्, अनन्तरं व्यञ्जनं परिवेशयति। प्रथमं व्यञ्जनं परिवेशयति, उपसेचनं परिवेशयति, अनन्तरं क्वथितं परिवेशयति, अनन्तरं तक्रम् अन्ते तक्रं परिवेशयति। माता भोजनस्य अन्ते किं परिवेशयति? तक्रं परिवेशयति। भोजनस्य अन्ते तक्रं परिवेशयति। परीक्षायाः अन्ते पत्रं ददातु। परीक्षायाः अन्ते पत्रं ददातु। उत्तरपत्रं भवति किल? तत् परीक्षायाः अन्ते उत्तरपत्रं ददातु। एकम् उदाहरणं वदति वा कोऽपि? कक्षायाः अन्ते मङ्गलश्लोकानि, शान्तिमन्त्रं, शान्तिमन्त्रं मङ्गलश्लोकानि भवन्ति। उत्तमम्।
इतोपि केऽपि सन्ति वा? कृपया प्रश्नस्य पत्रं दत्वा उत्तरपत्रं गृहं न स्वीकरोतु। अस्तु, भवान् किं वक्तुम् इच्छति इत्युक्ते भवन्तः सर्वे प्रश्नपत्राणि दत्वा उत्तरपत्राणि गृहं मा नयतु। तदेव किल? अस्तु, उत्तमं। पूजा अन्ते आरति करोमि। उत्तमम्। पूजायाः अन्ते हारति करोमि। उत्तमम्। भोजनस्य अन्ते ताम्बूलं स्वीकरोमि। उत्तमं, बहु उत्तमं। 10 दिन शिबिरानन्तरम् अहं संस्कृतं वदां शक्नोमि। उत्तमं, बहु उत्तमं, बहु उत्तमम्। इदानीं अहं कानिचन आरोग्यसम्बन्धिशब्दाः वदामि। खासं, खासं, कासं, ज्वरः, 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 शिरोवेदना, शिरोवेदना, उदरवेदना, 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 पीनसः, हच् हच्, पीनसः, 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 सूच्यौषधं, सूच्यौषधं, सूच्यौषधं। इदानीं यदा ज्वरः ज्वरं बहु भवति इत्युक्ते अतीव ज्वरः भवति, यदा अतीव ज्वरः भवति तदा सूच्यौषधं ददाति। करोना निवारितं सूचि औषधं। सूच्यौषधं तद् टीका अस्ति। सूच्यौषधम् इत्यपि वक्तुं शक्नुमः। तत् टीका, टीका अस्ति। ह्यः आरभ्य सन्ध्या भगिनी, ह्यः आरभ्य मम शिरोवेदना, पादवेदना, उदरवेदना, ज्वरः, कासं कासं च अस्ति। वदतु सन्ध्या। कृपया औषधं स्वीकरोतु। औषधं स्वीकरोतु। सन्ध्या भगिनी, भवती वदतु इदानीं। औषधं स्वीकर्तुम् इच्छामि वा न? औषधं स्वीकर्तुम् इच्छामि न इति नास्ति किल, तादृशम् अस्ति चेत् स्वीकर्तव्यमेव। औषधम् इच्छति वा? इच्छामि न वा तत् त्यजतु, निश्चयेन स्वीकरणीयं। स्वीकरणीयम्, अवश्यं स्वीकरणीयम्। अवश्यं स्वीकरणीयम्। उत्तमम्। इदानीं सन्ध्या भगिनी भवती वदतु। अहं यदुक्तवती तद् भवती वदतु। यः आरभ्य मम शिरोवेदना, भुजवेदना, पादवेदना, उदरवेदना सर्वं भवति। शीतलपानीयं स्वीकृतं वा? भवती शीतपानीयं स्वीकृतं वा? शीतपानीयं न अहं चिन्तितवती, न शरीरवेदना एव। शीतपातलं किं न स्वीकृतवती। किमपि न स्वीकृतवती वा? अस्तु, अहं सूच्यौषधं दास्यामि, अहं सूच्यौषधं दास्यामि। अस्तु वैद्य, ददातु। अस्तु, गुलिकाम् अस्तु। गुलिकाम् अस्तु वा? उत्तमं। गुलिकाम् अस्तु। लक्ष रूप्यकाणि कृपया पृच्छतु।
वैद्य उत्तमम् सूचौषधं मास्तु गुलिका ददातु मिथ्या वैद्य मिथ्या धनं मिथ्या रोगं मिथ्या धनं अस्तु अहं गुलिकामेव दास्यामि अस्तु धन्यवादः वैद्या यदि शिरोवेदनम् अस्ति यदि शिरोवेदनम् अस्ति शिरोवेदना अस्ति यदि शिरोवेदना अस्ति मार्गे भ्रमणं कुरु धावनं कुरु अस्तु अस्तु बहु सम्यक् महोदय यदि शिरोवेदना अस्ति त्वं प्राणायामं कुरु सदानंद महोदय यदि शिरोवेदना अस्ति तर्हि मोदानि बहूनि खादतु मोदकानि बहूनि बहु सम्यक् अस्ति अस्ति तथा दर्शनं जङ्गमयन्त्रं किमपि न पश्यतु मोदकम् एव औषधम् आं भगिनि शिरोवेदना अस्ति चेत् अहं कापीं पिबामि उत्तमम् उत्तमम् सम्यक् हसतु इदानीं वयं किञ्चित् सप्त ऋषीणां विषये जानीमः सप्त ऋषयः के इति जानीमः क्रतुः पुलहः पौलस्त्यः अत्रिः अङ्गीरसः वसिष्ठः मरीचिः इति सप्तर्षयः सप्त ऋषयः अस्माकं इतोपि ऋषयाः सन्ति किल इतोपि ऋषयः सन्ति किल केऽपि वक्तुं शक्नोति वा ऋषयः के सन्ति वसिष्ठः विश्वामित्रः रामायणे अपि अस्ति किल अगस्त्यः कौण्डिन्यः वाल्मीकि बृहस्पत्यः भरद्वाज गौतम अत्रि गौतमः मैत्रावरुणः व्यासमहर्षिः कश्यपः वसिष्ठमहर्षिः कौण्डिन्यसः कौण्डिन्यसः वदतु महोदय अत्रेय महर्षि अत्रि महर्षिः भृगुमुनि भृगुमहर्षिः उत्तमम् भरद्वाजमुनिः सर्वे मुनयः सन्ति उत्तमम् अस्तु अग्रे गच्छामः पराशरमहर्षि पराशरमहर्षिः उत्तमम् अग्रे गच्छामः वा अस्तु इदानीं सर्वे सम्यक् संस्कृतं जानन्ति किञ्चित् सम्यक् एव जानन्ति किल अतः किञ्चित् अग्रे गच्छामः वयं ह्यस्तनकक्षायां वा गतसप्ताहकक्षायां वा कानिचन विभक्तयः पठितवन्तः रामः गच्छति सीता गच्छति चमसः अस्ति चषकः अस्ति रामं पश्य पुस्तकं पठामि अहं पुस्तकं पठामि रामः वनं गच्छति बालः ग्रामं गच्छति एतद् नाम भगिनी एतद् चतुर्थी आम् तदेव चिन्ता सिक्स्त् अनन्तरं दण्डेन आरक्षकः ताडयति अध्यापकः दण्डेन ताडयति
अहं चमसेन खादामि, अहं हस्तेन खादामि, अहं पादाभ्याम् अस्ति, अहं चमसेन जलं पिबामि, अहं चषकेन जलं पिबामि, तादृशम्। रामः लक्ष्मणेन सह वनं गच्छति, तादृशं पठितवन्तः। अनन्तरं अत्र आञ्जनेयः सीतायाः कृते अङ्गुलीयकं दत्तवान्। आञ्जनेयः सीतायाः कृते अङ्गुलीयकं दत्तवान्। रामः आञ्जनेयस्य कृते अङ्गुलीयकं दत्तवान्। एतादृशम् अस्ति। सीतायाः कृते रामस्य कृते तत् उपयोगं कर्तुं शक्नुमः, किन्तु तस्मिन् स्थाने वयं सीतायै, आञ्जनेयः सीतायै अङ्गुलीयकं दत्तवान्, रामः आञ्जनेयाय अङ्गुलीयकं दत्तवान्। राष्ट्रपतिः तत्र तिम्मक्कायाः कृते प्रशस्तिं दत्तवान्। अत्र राष्ट्रपतिः तिम्मक्कायै प्रशस्तिं दत्तवान् इति वक्तुं शक्नुमः। एतादृशं रामः रामाय, लक्ष्मणः लक्ष्मणाय, अध्यापकः अध्यापकाय, सीता सीतायै, वैद्या वैद्यायै, शिक्षिका शिक्षिकायै, गीता गीतायै, नर्तकी नर्तक्यै, लेखनी लेखन्यै, सन्ध्या भगिनी सन्ध्या भगिन्यै, सुधा भगिनी सुधा भगिन्यै, अहं सन्ध्या भगिन्यै लेखनीं ददामि, अहं सन्ध्या भगिन्यै चमसं ददामि। अवगतम्? इदानीं किमपि प्रयत्नं कुर्वन्तु। रमेशः सीतायै मधुरं ददाति, अहं सीतायै मधुरं ददामि। रमेशः शिक्षिकायै सुधाखण्डं ददाति। उत्तमम्। अहं नर्तक्यै आभरणं ददामि। उत्तमम्। इतोपि गीतायै कन्दुकं ददामि। उत्तमम् उत्तमम्। अहं सुशीलायै उपनेत्रं ददामि। उत्तमम्। रमेशः नर्तक्यै आभरणं दत्तवान्। उत्तमम्। सुधा महोदये। रमेशः नर्तक्यै धनं दत्तवान्। उत्तमम्। शोभिता महोदये। अहं गीतायै कन्दुकं ददामि। उत्तमम् उत्तमम्। सावित्री महोदये। अहं शिक्षिकायै मधुरं ददामि। उत्तमम्। रमेशः सुशीलायै शाटिकां दत्तवान्। उत्तमं बहु उत्तमं। शान्ति महोदय महोदये भवती सीता स्थाने लक्ष्मणः इति स्वीकरोतु। लक्ष्मणः लक्ष्मणाय लक्ष्मणाय लेखनीं ददातु, अङ्कनीं ददातु, चमसं ददातु। ओके वदतु। रमेशः लक्ष्मणाय लेखनीं दत्तवान्। ओके ओके। रमेशः लक्ष्मणाय पुस्तकं दत्तवान्। उत्तमं बहु उत्तमम्। रमेशः सुशीलायाः सुशीलायै उपनेत्रं दत्तवान्। उत्तमं। शान्ति महोदये।
ma'am. So once you log in, you go click here and say my team. Once अहं सुशीलाया उपनेत्रं ददामि. उत्तमं सुशीलायै Once you click on उपनेत्रं ददामि उत्तमं स्त्रीलिङ्ग सुशीलाया वा सीताया सुशीलाया सीतायै सुशीलायै बालकस्य नाम सुशीला बालिकायै बालकस्य नाम सुशील अस्ति चेत् सुशीलाय सम्यक् वा? सुशीलाय बालकः अस्ति चेत् सुशीलाय सुशीलः इति बालकस्य नाम अस्ति चेत् सुशीलाय रामाय लक्ष्मणाय भिक्षुकाय गणेशाय अहं गणेशाय मोदकं ददामि अहं भिक्षुकाय धनं ददामि उत्तमम् उत्तमं सनन्दन महोदय हिमा भगिनी वदतु रमेशः कलाकार्ये आभरणं ददाति उत्तमं शान्ति महोदय मैम कैन आई से सीता जटायैः सर्व आभरणं दत्तवती कैन आई से लाइक दैट जटायुः मास्तु उकारान्तपदम् अस्ति किल अतः ओके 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 किन्तु जटायोः कृते न दत्तवती अस्तु चिन्ता नास्ति भवती किं वक्तुं शक्नोति आञ्जनेयाय सीता आञ्जनेयाय चूडामणिं ददाति no Sita gives all drops all her ornaments right क्षिपति okay क्षिपति एव किल ओके अस्तु सनन्दं महोदय मेहा महोदये रमेश गीताये कुन्दकं ददाति उत्तमं गीता महोदये ओके ददाति इस् फॉर पुल्लिंग ददाति कस्यापि रमेशः ददाति सीता ददाति अन्यः अस्ति चेत् ददाति अहम् अस्मि चेत् ददामि अहं मी भवति अन्य सर्वे ति ददाति रमेशः ददाति सीता ददाति किं रमा ददाति आञ्जनेयः ददाति कार्तिकेयः ददाति केवलम् अहम् अस्ति चेत् ददामि अहमस्मि चेत् ददामि आचार्य वन संशय अस्ति एकनिमिषं सनन्दं महोदय वदति अनन्तरं वदतु अहं वैद्याय धनं न ददामि गुलिकां प्राप्नोमि अस्तु उत्तमं भगिनी कृपया दत्ताय स्वर्णचषकं ददातु उत्तमम् अस्तु अहं तस्मिन् चषके संध्यायै जलं ददामि ओ उत्तमम् उत्तमं बहु उत्तमं आचार्य वदतु द्रोणाचार्य पाण्डवाय धनुर्विद्या पठितवान् ददाति किमपि ददाति स्वीकरोति तादृशं पठितवान् बहु उत्तमम् अस्ति द्रोणाचार्यः पाण्डवानां कृते पाठितवान् अतः तत् सम्यक् एव किन्तु इदानीं मास्तु तत् तत् बहुवचनमपि भवति किल अतः हीमा भगिनी वा प्रश्नं पृच्छति कृपया पृच्छतु आचार्य वन for one word I have doubt vignata or vigyata how you pronounce तद् भिन्नरूपेण भिन्नेषु प्रान्तेषु जनाः वदन्ति अतः वयं तु ज्ञास्यति इत्येव वदामः केचन अन्यरूपाणि अपि वदन्ति इत्युक्ते
ज्ञास्यति केचन वदन्ति, ज्ञास्यति केचन वदन्ति, तद् So भिन्न भिन्न we can call रूपाणि। Vigyat, no? My son's name I kept Vigyat. Someone was telling Vignath. So I was wondering, have I kept it wrongly or what? That's why. न भवती सम्यक् एव स्थापितवती। यदा भवत्याः इत्युक्ते मातृभाषानुगुणेन तत् कथं वदामः इति। Gna or Gya. Correct. विज्ञात् इति अपि अस्ति। भवती यदा वदति किमस्ति? विज्ञात्। विज्ञात् अपि भवत्याः इच्छा, किन्तु संस्कृते ज्ञा इति पदं कथम् आगच्छति इति संयुक्ताक्षरं किल, अतः तादृशं केचन वदन्ति तादृश विज्ञात्। इदानीम् अहं मम मातृभाषा किं इन्फ्लुयेन्स् प्रकारं ज्ञा एव वयं वदामः, विज्ञात् इत्येव वयं वदामः। आज्ञा अपि, आज्ञा, प्राज्ञा, तादृशम्। केवलम् उच्चारणे किञ्चित् भिन्नभेदाः भवन्ति। Correct. Okay. Because English we need to write Gna or Gya, no, GY or GN. English it is different. Sanskrit and Hindi same. English त्यजतु, भवती यदा स्थापितवती तदा सम्यक्। धन्यवादः। अस्तु इदानीं वयं क्रीडामः वा? एकनिमिषं भगिनि, वयं तदपि पञ्चमी विभक्ति अपि एकवारं पश्यामः। किञ्चित् अन्ते क्रीडामः, क्षमताम्। अस्तु, वयं विद्यालयतः आपणं गच्छामि, आपणतः गृहं गच्छामि, गृहतः विद्यालयं गच्छामि, एतादृशं। लोकयानं बेङ्गलूरुनगरतः मैसूरुनगरं गच्छति, एतादृशं वयं ज्ञातवन्तः। किन्तु अत्र तः इति स्थाने बेङ्गलूरुनगरतः इत्यपि सम्यक् एव, बेङ्गलूरुनगरात् इत्यपि सम्यक् एव। बेङ्गलूरुनगरात्, रामः रामात्, गणेशः गणेशात्, चषकः चषकात्, चमसः चमसात्, नगरं नगरात्, तादृशं भवति। अनन्तरं स्त्रीलिङ्गे यथा अस्ति, नदी अस्ति, नद्याः जलमानय, नदीतः जलमानय, नद्याः जलमानय, समानमेव। नदीतः जलमानय, नद्याः जलमानय। घटात्, घटः, घटात् जलं स्वीकरोमि, घटात् जलं स्वीकरोमि। कन्याकुमारीतः अथवा कन्याकुमार्याः तिरुवनन्तपुरं गच्छामि, कन्याकुमार्याः तिरुवनन्तपुरं गच्छामि, एतादृशम्। अस्तु, अग्रे एकवारं तद् दर्शयति वा भगिनी? विभक्तयः विभक्तयः अत्र वयं सप्तविभक्तयः, संस्कृते सप्तविभक्तयः सन्ति। ते के? प्रथमा विभक्तिः, द्वितीया विभक्तिः, तृतीया विभक्तिः, चतुर्थी विभक्तिः, पंचमी विभक्तिः, षष्ठी विभक्तिः, सप्तमी विभक्तिः, अनन्तरं संबोधन विभक्तिः। शिबिरमेव भगिनि, शिबिरं 7-8 अस्ति किल, अत्र पश्यन्तु 11 स्लाइड नंबर 11। अत्र विभक्तयः सप्त विभक्तयः सन्ति। कति विभक्तयः सन्ति?
कति सप्तविभक्तयः सन्ति संस्कृते सप्तविभक्तयः सन्ति। सम्बोधनप्रथमा विभक्तिः इत्यपि अस्ति, किन्तु तत् केवलं सम्बोधन। यदा वयं आह्वयामः भोः मित्रा भोः इति वयम् आह्वयामः तदानीमेव सम्बोधनं भवति। इदानीं सप्तविभक्तयः। प्रथमा विभक्तिः सब्जेक्ट्, द्वितीया ऑब्जेक्ट, तृतीया वित्, चतुर्थी फॉर, पंचमी फ्रॉम, षष्ठी रिलेशन, सप्तमी इन और ऑन। इदानीं वयं प्रथमा इत्युक्ते रामः, द्वितीया रामं, तृतीया रामेण, चतुर्थी रामाय, पंचमी रामात्, षष्ठी रामस्य, सप्तमी रामे। इदानीं वयं पुल्लिङ्गशब्दं जानीमः, अकारान्त पुल्लिङ्गशब्दः। इदानीं पश्यतु, रामः ददाति, रामः धनं ददाति, रामं पश्यतु, रामेण सह गच्छतु, रामाय पुस्तकं ददातु, रामात् पुस्तकं स्वीकरोतु, रामस्य पिता दशरथः, रामे उत्तमगुणानि सन्ति। अवगतम्? एतत् किञ्चित् अभ्यासः करणीयः, किञ्चित् चिन्ता मास्तु, वयं कुर्मः। रामः गच्छति, सीता रामं पश्यति, रामेण सह लक्ष्मणः वनं गच्छति, रामाय मधुरं ददातु, रामात् उत्तमगुणान् स्वीकरोतु, रामस्य पिता दशरथः, रामे उत्तमगुणाः सन्ति। एतादृशं स्त्रीलिङ्गे अपि अस्ति। किञ्चित् अभ्यासं ददामि अद्य। गृहे कृपया कुर्वन्तु। इदानीं सीता अस्ति, सीता, सीतां, सीतया, सीतायै, सीतायाः, सीतायाः, सीतायाम्। आकारान्त स्त्रीलिङ्गपदम्। ईकारान्त स्त्रीलिङ्गपदं भवति नदी, नदीं, नद्या, नद्यै, नद्याः, नद्याः, नद्याम् इति। इदानीं भवन्तः सर्वे स्वयं रचयन्तु, इत्युक्ते वाक्यानि रचयन्तु। उदाहरणम् अहं वदामि। रामः धनं ददाति, रामः ददाति, ददाति इति क्रियापदं स्वीकुर्वन्तु। रामः धनं ददाति, रामः ददाति प्रथमा, रामः धनं, धनम् इति द्वितीयायाम् अस्ति। रामः धनं ददाति, रामः हस्तेन धनं ददाति, रामः हस्तेन धनं ददाति, रामः भिक्षुकाय, भिक्षुकः, भिक्षुकाय हस्तेन धनं ददाति, रामः भिक्षुकाय हस्तेन धनं ददाति, रामः स्यूतात्, स्यूतात् हस्तेन भिक्षुकाय धनं ददाति, दशरथस्य पुत्रः रामः, दशरथस्य पुत्रः रामः स्यूतात् भिक्षुकाय हस्तेन धनं ददाति। कुत्र ददाति? देवालये। दशरथस्य पुत्रः रामः देवालये स्यूतात् भिक्षुकाय हस्तेन धनं ददाति। ये सप्तविभक्तयः एकस्मिन्नेव वाक्ये आगतं किल? अतः कृपया
अभ्यासं कुर्वन्तु। अद्य सर्वे अपि गृहे अभ्यासं कुर्वन्तु। अस्तु, अग्रिमं गच्छामः। एतत् सर्वे जानन्ति, रामरक्षास्तोत्रमस्ति किल, तत्र एतदस्ति। तत्र 7 विभक्तयः सन्ति। अत्र पश्यन्तु, रामः राजमणिः सदा विजयते, रामं रमेशं भजे, रामेण अभिहता निशाचरचमूः, रामाय तस्मै नमः। रामात् नास्ति परायणं परतरं, रामस्य दासोऽस्म्यहं, रामे चित्तलयः सदा भवतु मे, भो राम मामुद्धर। अत्र सम्बोधनमपि आगतं, भो राम इति सम्बोधनमस्ति, भो राम इति। रामः रामं, रामेण रामाय, रामात् रामस्य रामे। इदानीं पश्यन्तु, चतुर्थी विभक्ति यदस्ति, रामाय नमः, कृष्णाय नमः, गणेशाय नमः। यदा वयं अष्टोत्तरम् इदानीं गृहम् अनन्तरं कक्षा अनन्तरं सर्वे गृहे एकवारं पुस्तकम्, अष्टोत्तरपुस्तकम्, अष्टोत्तरशतनामावलिः इति पुस्तकं भवति किल, तद् उद्घाटयतु। तत्र पश्यन्तु, सर्वे चतुर्थी विभक्तिः भवति। रामाय नमः, कृष्णाय नमः, दामोदराय नमः, सीतायै नमः, लक्ष्म्यै नमः, सरस्वत्यै नमः। सर्वे पश्यन्तु, श्वः वदन्तु। ओम नमः शिवाय। ओम नमः शिवाय, शिवाय, शिवाय नमः। अस्तु वा? अस्तु, संध्यायै नमः, संध्यायै नमः, संध्यायै नमः, आचार्यै नमः, आचार्यै नमः। उत्तमम्। भगिनी, इदानीं स्पर्धा प्रति गच्छामः वा? आमाम्, अहं दर्शयामि। इदानीं स्पर्धा अस्ति, क्विज़् अस्ति। आं वा? शुभशायः। स्वागतम्। अत्र दृश्यते वा? स्पर्धा दृश्यते वा? दृश्यते। नमस्कारः, स्वागतम् इति। इदानीं कृपया हस्तम् उपरि करोतु, अथवा वदतु, अहं वदामि इति अहं दास्यामि अवकाशः। ककाराः सर्वे सप्तककाराः स्मरन्ति वा? सप्तककारान् स्मरन्ति वा सर्वे? सप्तककाराः के इति? किं, कुत्र, कति, कदा, कुतः, कथं, किमर्थम् इति अस्ति। भवत्याः नाम किं? भवती कुत्र निवसति? भवती कदा उत्तिष्ठति? कति अङ्गुल्यः सन्ति? हस्ते कति अङ्गुल्यः सन्ति? किं, कुत्र, कति, कदा, कुतः? भवती कुतः आगच्छति? भवती किमर्थं संस्कृतं पठति? भवती कथम् अस्ति? अस्तु, अग्रे दर्शयतु। भगिनी, यः संख्या दत्तवती खलु, एकं संख्या दत्त, किन्तु ते स्मरन्ति वा इति अहं न जाने। अस्तु, चिन्ता नास्ति, अहम् आह्वयामि। सर्वे अहं वदामि अथवा हस्तम् उपरि करोतु, अथवा अहं वदामि इति वदन्तु। दर्शयतु। गान्धी जयन्ती अक्टोबर् 2 दिनाङ्के अस्ति। प्रश्नः करणीयः। कः करोति प्रश्नः? का करोति? दीपा महोदये वदतु। गान्धी जयन्ती कदा भवति? कदा अस्ति? उत्तमम्, उत्तमम्। दीपा महोदय। बेङ्गलूरु कर्णाटकराज्ये अस्ति। सत्यवती महोदये। बेङ्गलूरु नगरं कुत्र अस्ति? उत्तमम्, उत्तमम्।
भ्रमरा महोदये अहम् इदानीं जयनगरतः आगच्छामि. Can I say, ma'am? शान्ति महोदय वा वदतु. कुतः आगच्छामि. उत्तमम्. अहं कुतः आगच्छामि. अनन्तरं भगवत् महोदय चेन्नईतः 5 जनाः शिबिरम् आगताः. भगवत् महोदय भ्रमरा महोदय कति जनाः शिबिरं आगताः. उत्तमं. कति जनाः शिबिरम् आगताः. उत्तमं. किं चेन्नईतः कति जनाः शिबिरम् आगताः. उत्तमम्. इदानीं भगवत् महोदय माता दर्शनार्थं मन्दिरं गच्छति. माता किमर्थं मन्दिरं गच्छति. उत्तमं. माता किमर्थं मन्दिरं गच्छति. उत्तमं. श्रेयस महोदय भवान् सम्यक् अस्ति. भवान् कथम् अस्ति. भवान् कथम् अस्ति. अस्तु सावित्री. किमर्थम् अस्ति, इस् इट् करेक्ट्. किमर्थम् अस्ति. भवान् किमर्थम् अस्ति इत्युक्ते वयाजु गृहम् अस्ति. सम्यक् अस्ति. अस्तु. कथम् अस्ति इत्येव सम्यक्. उत्तमम्. अनन्तरं गणेश भट्ट महोदयः अग्रे गच्छतु भगिनि. सप्तकारान् कृतवन्तः. इदानीम् एकवचनम्. अहं पुस्तकं पठामि. म्यूट् अस्तु. इदानीं श्रेयस महोदयः उक्तवान् वा. श्रेयस महोदय अहं पुस्तकं पठामि. प्रयत्नं करोतु. प्रश्न एकवचनम् अस्ति. अहं पुस्तकं पठामि. इदानीं पश्यतु. अहं वदामि, वयं वदामः, अहं पश्यामि, वयं पश्यामः. तादृशम्. अहं पुस्तकं पठामि. ओके, तो बहुवचन में कन्वर्ट पश्यामः. वयं पुस्तकं पठामः. वदतु. वयं पुस्तकं पठामः. उत्तमं. वयं पुस्तकानि पठामः अपि सम्यक् एव, किन्तु केवलम् अत्र पुस्तकम् अपि सम्यक् एव, पुस्तकानि अपि सम्यक्. चिन्ता नास्ति. उत्तमम्. इदानीं दत्तु महोदय नर्तकी आपणं गच्छति. नर्तक्यः आपणं गच्छन्ति. उत्तमं. नर्तक्यः आपणं गच्छन्ति. धन्यवादः. गणेश भट्ट महोदय भवान् गृहपाठं लिखतु. भवान् पठतु. भवन्तः पठन्तु. भवन्तः पश्यन्तु. तादृशं वक्तव्यम्. भवान् भवन्तः गृहपाठं लिखन्तु. उत्तमं. भवन्तः गृहपाठं लिखन्तु. उत्तमम्. अग्रे गौरी महोदये सा जलं पिबति. ते जलं पिबन्ति. ताः जलं पिबन्ति. उत्तमं. ताः जलं पिबन्ति. गीता महोदये वाहनं तत्र गच्छति. फलं फलानि, पुष्पं पुष्पाणि. तादृशं वाहनं वाहनानि. उत्तमं. वाहनानि तत्र गच्छन्ति. उत्तमं. बहु उत्तमं. वाहनानि तत्र गच्छन्ति. गीता हनुमान् महोदये बालकः क्रिकेट् क्रीडति. बालकाः क्रीडन्ति. बहु उत्तमं. बहु उत्तमं. बालकाः क्रिकेट् क्रीडन्ति. उत्तमम्. इदानीं हेमा महोदये तः पर्यन्तम्. अहं
पञ्चवादनतः षड्वादनपर्यन्तं योगासनं करोमि। अहं बेङ्गलूरुनगरतः मैसूरुनगरपर्यन्तं गच्छामि। तादृशम्। अहं सार्ध एकवादनतः त्रिवादनपर्यन्तं I need to speak, she need to reply. Who has to reply? Acharya? न न न सा सामान्य वदति, भवती प्रश्नस्य समाधानं वदतु, चिन्ता नास्ति। तः बेङ्गलूरु नगरे पर्यन्त किं गच्छति? अहं बेङ्गलूरुतः काशी पर्यन्तं गच्छामि। Okay, no need to like put as a question. Okay, okay. I thought तः पर्यन्तम् अस्ति किल? okay. अहं बेङ्गलूरुतः अहं बेङ्गलूरु पर्यन्तं काशी गच्छामि। बेङ्गलूरुतः काशी पर्यन्तं गच्छामि। तादृशं वक्तव्यं। पुनः एकवारं वदतु। अहं बेङ्गलूरुतः काशी पर्यन्तं गच्छामि। उत्तमं, बहु उत्तमम्। इदानीं मेहा महोदये। गोपाल प्रातः 7 वादनतः 7 वादनतः 8 वादनपर्यन्त योगासनं करोति। उत्तमं। गोपालः प्रातः 7 वादनतः 8 वादनपर्यन्तं योगासनं करोति। उत्तमं। निवास महोदय, भवान् न वदति अद्य? अस्तु। सनन्दं महोदय। सः अन्म्यूट् न कर्तुं शक्नोति। विवेकः प्रातःकालतः सायंकालं पर्यन्तं ध्यानं करोति। उत्तमं। सायंकालपर्यन्तं, सायंकालम् इति मास्तु, सायंकालपर्यन्तम्। उत्तमं, बहु उत्तमम्। अहमपि प्रातःकालतः सायंकालपर्यन्तं ध्यानं करोमि। उत्तमं, बहु उत्तमं। सत्यं वा? शान्ति महोदय। अस्तु महोदय। शान्ति महोदय। अतः यतः वयं कृतवन्तः किल, आरोग्यं सम्यक् नास्ति। अस्तु, अहम् एकम् उदाहरणं वदामि। वृष्टिः अस्ति, अतः बहिः न गच्छामि। बहिः न गच्छामि यतः वृष्टिः अस्ति। इदानीं भवती वदतु, आरोग्यं सम्यक् नास्ति, अतः चिकित्सालयं गच्छामि। सॉरी, चिकित्सालयं गच्छामि यतः आरोग्यं सम्यक् नास्ति। उत्तमं, बहु उत्तमम्। अस्तु, सत्यवती महोदये कृपया वदतु। सत्यवती महोदये अस्ति वा? अन्म्यूट् करोतु कृपया। Can I say, ma'am? Okay. करोमि। Okay. सत्यवती। आं भगिनि। कृपया वदति वा संस्कृतं? वदामि। अहं स्वास्थ्यः अस्ति, अतः संस्कृतं सुलभम्, अतः यतः न भवती एतादृशं वदतु, आरोग्यं सम्यक् नास्ति अतः चिकित्सालयं गच्छामि। चिकित्सालयं गच्छामि यतः आरोग्यं सम्यक् नास्ति, तादृशं वदतु। संस्कृतं सुलभम्, अहं संस्कृतं पठामि। अतः संस्कृतं सुलभं। संस्कृतं सुलभम्, अतः संस्कृतं पठामि। उत्तमं। यतः संस्कृतं सुलभं संस्कृतं पठामि। अहम् एकवारं वदामि। संस्कृतं सुलभम्, अतः अहं संस्कृतं पठामि। अहं संस्कृतं पठामि यतः संस्कृतं सुलभं। पुनः एकवारं वदति वा? अहं संस्कृतं पठामि यतः संस्कृतं
सुलभम् पुनः संस्कृतं सुलभम् अतः संस्कृतं सुलभम् अतः अहं संस्कृतं पठामि। अवगतं वा? अवगतम्। यतः is so, यतः is if. न तादृशं न। आङ्ग्ल अनुवादं मास्तु कृपया। अतः अस्तु। अतः इज देयरफॉर। संस्कृतं सुलभं तेलुगु माध्यमेन अतः इत्युक्ते అందుకని, यतः इत्युक्ते ఎందుకంటే। अतः Hence and therefore. स्वभाषया अनुवादं कुर्वन्ति चेत् किञ्चित् सुलभं भवति। यतः అంటే ఏ కారణం చేతనే కదా, ఎందుకంటే ఎందుకంటే కాబట్టి ఎందుకంటే యతः సంస్కృతం సులభం अतः अहं संस्कृतं पठामि। अहं संस्कृतं पठामि यतः संस्कृतं सुलभं। संस्कृतं सुलभम् अतः अहं संस्कृतं पठामि। अतः यतः केवलं वाक्यद्वय मध्ये एव तिष्ठन्ति, पूर्वं वा अनन्तरं वा न तिष्ठन्ति। अस्तु अग्रिमम् इदानीं कस्य अवसरः? सावित्री महोदये भवती वदति वा? तस्य मूल्यम् अधिकम् अतः वस्त्रं मास्तु। वस्त्रं मास्तु यतः तस्य मूल्यम् अधिकम्। उत्तमं, बहु उत्तमम्। अवगतं किल? मास्तु, what does मास्तु mean? मास्तु भवती जलं स्वीकरोतु। मास्तु अहं शीतलपानीयं स्वीकरोमि, फलरसं स्वीकरोमि। इदानीं शोभिता महोदये, अत्र यदि तर्हि इति उपयोगं करोतु कृपया। यदि वृष्टिः अस्ति तर्हि छत्रं स्वीकरोतु, तादृशं वक्तव्यम्। यदि विद्युत् अस्ति तर्हि दीपः ज्वलति। उत्तमं। यदि विद्युत् अस्ति तर्हि दीपः ज्वलति। उत्तमं। सुधा महोदये, यदा तदा। यदा सूर्योदयं भवति तदा अहम् उत्तिष्ठामि। उत्तमं। यदा सूर्योदयं भवति तदा अहम् उत्तिष्ठामि। उत्तमम्। उमा महोदये। महोदये, यदा बुभुक्षा अस्ति तदा अहं फलं खादामि। अस्तु, अत्र कृपया अत्र स्वीकरोति वा? अत्र उदाहरणं स्वीकरोति वा? आं महोदय। सिंहः गर्जति। यथा तथा उपयोगं करोतु। यदा सिंहं गच्छति, वदति, वदति तद् किञ्चित् सम्यक् नास्ति। वदति, नेता वदति, सिंहः गर्जति, नेता। यथा सिंहं गच्छति तथा नेता वदति। उत्तमं। नेता वादति। वादति न वदति, तद् उट्टङ्कनदोषः। ओके। नेता सिंहः अस्ति वा? नेता सिंहः अस्ति वा? सः तादृशं वदति। केपि प्रश्नः पृच्छन्ति वा? कापि प्रश्नः? नेता मीनिंग व्हाट मैम? नेता, नेता, मोदी नेता। जनरल। नेता इज लीडर। अस्तु, अग्रे गच्छामः वा? इदानीं सम्यक् अस्ति किल? अग्रे गच्छामः। अस्तु, विभक्तिः। इदानीमेव वयं जानीमः विभक्तिः। केऽपि वक्तुं शक्नोति वा?
छात्राः प्रकोष्ठे सन्ति। उत्तमं, प्रकोष्ठे सन्ति। यः अथवा या उक्तवती कृपया सा पुनः मा वदतु, अन्येषां कृते कृपया ददातु, अवकाशं ददातु। अस्तु, उत्तमं भ्रमर महोदय, उत्तमम्। अहं चषकः जलं पिबामि। चषकः, अहं स्वर्णचषकेन जलं पिबामि। उत्तमम् उत्तमं, बहु उत्तमम्। अहं विद्यालये, वदतु सनन्दं महोदय। अहं तस्य सुवर्णचषकं चोरयामि। उत्तमम्। अत्र अहं विद्यालयः गच्छामि। विद्यालयः वदति वा? अहं विद्यालयं गच्छामि। उत्तमम्, अहं विद्यालयं गच्छामि। धनिकः भिक्षुकः धनं ददाति। वदतु भगवत् महोदय, दीपा महोदय, शान्ति महोदय, वदतु। धनिकः भिक्षुकेन धनं ददाति। भिक्षुकाय। उत्तमं भगवत् महोदय। धनिकः भिक्षुकाय, इदानीमेव वयं पठितवन्तः किल, भिक्षुकाय धनं ददाति। अहं मित्राय पुस्तकं ददामि। अहम् अनुजाय लेखनीं ददामि। अहम् अग्रजाय अङ्कनीं ददामि। अस्तु, सीतापतिः रामः। सीतायाः पतिः रामः। उत्तमम्। अत्र वयं चिन्तितवन्तः किल, रामाय, रामभद्राय, रामायः पत्नीः सीता, रघुनाथाय, नाथाय, सीतायाः पतये नमः। अत्र पश्यन्तु, रामाय, रामभद्राय, रामचन्द्राय, चतुर्थी विभक्ति, सर्वं चतुर्थी विभक्ति। सीतायाः पतिः रामः। उत्तमं। हस्तः फलं पतति। कः वदति? हस्तस्य। हस्तात्। उत्तमं, हस्तात्। का उक्तवती हस्तात् इति? भ्रमर। भ्रमर, उत्तमं। हस्तात् फलं पतति, हस्तात् चमसः पतति, हस्तात् लेखनी पतति, हस्तात् अङ्कनी पतति, हस्तात् पत्रं पतति, हस्तात्। अहं भवन्तः कृते यूट्यूब लिंक्स शेयर कृतवती किल, तत्रैव प्रत्येकस्य दिनस्य भवति। अहं सायंकालाभ्यन्तरे अपलोड करोमि, अतः भवन्तः पुनः तत्र गत्वा द्रष्टुं शक्नुवन्ति। नास्ति चेत् वयमपि स्थापयामः, प्रथमा, द्वितीया, तृतीया, तत् कथं भवति इति। कृपया अभ्यासं कुर्वन्तु। अस्तु, अभवत् वा भगिनी? संख्या अस्ति, संख्या 56, तावत् 56। गौरी महोदये 50। 56। षट् 50। उत्तमं, दृष्ट्वा वदतु, चिन्ता नास्ति। षट् 50। परीक्षा नास्ति। 50। 45 गणेश भट्ट महोदय। 45। 45। अस्तु, उत्तमं। गणेश भट्ट महोदय 18 इत्यपि वदतु। 28। 18। उत्तमम्, 18। अत्र पश्यन्तु, एकम् अस्ति किल, अतः 10, 10। Yes. 10 इति। अस्तु, दीपा महोदये। बहु सरलम्। आं भगिनि। 9। उत्तमं। श्रेयस महोदय 78। सप्त 8। प्रथमम् 8 भवति।
अष्टसप्ततिः उत्तमं गौरी महोदये 37 सप्तत्रिंशत् गीता महोदये उत्तमम् उत्तमम् गीता महोदये बहु सुलभमस्ति पञ्च उत्तमम् उत्तमं गीता हनुमान् महोदये सम्यक् न श्रूयते। Hello, I'm not. Hello. वदतु। 77 सप्तसप्तविंशतिः सप्तसप्ततिः शान्ति महोदये 89 नव अष्टतिः I don't know अष्टविंशत् नवाशीतिः ओके 24 मेहा महोदये चत्वारिविंशतिः चतुर्विंशतिः 90 हीमा महोदये नवतिः सुधा महोदये 100 शतम् उत्तमं शतं तेण्डुल्कर् तावदेव धन्यवादः दर्शयतु अस्तु धन्यवादः सन्ध्या भगिनी स्वागतम् इदानीं वयम् एकं गीतं गायामः किन्तु तत् किम् इति तादृशध्यानं मा ददातु किमर्थं चेत् तत् मध्यमपुरुषे अस्ति वयं अस्माकं 10-दिनशिबिरे केवलं प्रथमपुरुषः उत्तमपुरुषः जानीमः प्रथमपुरुषः इत्युक्ते अन्यः रामः सीता लक्ष्मणः भवान् भवति तादृशम् उत्तमपुरुषः इत्युक्ते अहं वयं तादृशं मध्यमपुरुषः त्वम् इति भवति चटका चटकारे चटका चेव चेव कूजसि त्वं विहगा चटका चटकारे चटका चेव चेव कूजसि त्वं विहगा नीडे निवसि सुखे नडयसे खादति फलानि मधुराणि नीडे निवसि सुखे नडयसे खादति फलानि मधुराणि विहरसि विमले विपुले गगने नास्ति जन खलु वारयिता चटका चटकारे चटका चेव चेव कूजसि त्वं विहगा चणकं स्वीकुरु पिबरे नीरं त्वं पुनरविरट चेव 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 तोषय मां कुरु मधुरालापं पाठय मामपि तव भाषं चटका चटकारे चटका चेव चेव कूजसि त्वं विहगा चटका चटकारे चटका चेव चेव कूजसि त्वं विहगा अवगतम् अत्र किं वदति चटका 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 इत्युक्ते स्पैरो तत् किं वदति चेव चेव इति कूजति चेव चेव कूजति विहगा विहगा आकाशे विहरति नीडे निवसति सुखेन डयते डयते इत्युक्ते आकाशे गच्छति सुखेन गच्छति मधुराणि फलानि खादति कः स्क्रीन्शाट् सन्ध्या भगिनी भवत्याः
जूम शेयर अस्ति। अनन्तरं विपुले गगने, विमले विपुले गगने इत्युक्ते बहु विशाल गगने आकाशे सुखेन डयति, कोऽपि न वारयति। अत्र मा आगच्छतु, अत्र मा विहरतु, अत्र मा भवतु इति कोऽपि न वदति, कोऽपि न वदति, सुखेन डयति। तावदेव अस्ति। किं वदति? मामपि भवतः भाषा पाठयतु इति वयं वदामः चटकविषये, चटकस्य कृते चटकाय वदामः। अस्तु, केऽपि संशयाः सन्ति वा? स्पर्धा कथमस्ति? संशयानि न, अभ्यासकृत्यानि बहु सुन्दराणि, प्रथमवारं पश्यामि। धन्यवादः भगिनी। विहरति अर्थ? विहरति इत्युक्ते इतस्ततः गच्छति, भ्रमरं, रोमिंग, रोमिंग, तदपि समानमेव। दयति, दयते, क्षमतां, दयते, इत्युक्ते फ्लै। धन्यवादः भगिनी। उत्तमम्। अस्तु, समापयामः वा? इतोपि संशयाः सन्ति वा? दयते विहागात् सेम् न। विहरति इत्युक्ते इतस्ततः गच्छति, डयते डयति फ्लै, आकाशे डयते। धन्यवादः। इतोपि संशयाः सन्ति वा? नास्तु मास्तु समानमेव वा? नास्ति, नास्ति इत्युक्ते कूपी अस्ति, कूप्यां जलम् अस्ति, एतत् कूपी इति चिन्तयतु, कूप्यां जलं नास्ति। भवान् मम कृते मधुरं ददाति, मास्तु, अहं मधुरं न खादामि, मास्तु। तत्र यदा अहं न इच्छामि, मास्तु। नास्ति इत्युक्ते अत्र नास्ति, अत्र नास्ति, लेदु वस्तु। Madam, little bit English now. Sorry about that. तदेव सम्यक् अस्ति। तदेव Saturday Sanskrit sloka meaning also we have to say, meaning also we have to tell. Suppose we bring Sanskrit sloka meaning also. शनिवासरे वा? शनिवासरे। भवत्याः इच्छा, किञ्चित् सुलभतया वक्तुं शक्नोति चेत् वदतु। मैम ఏదైనా టైం లిమిట్ అక్షరాణి न सन्ति। వదతు। ఇంతసేపు అని టైం లిమిట్ ఉందా మ్యామ్? कृपया సాటర్డే निमेषत्रयं स्वीकुर्वन्तु। निमेषत्रयं। ओके, निमेषत्रयं। ओके। अस्तु, इदानीं पत्रमस्ति, अक्षरं नास्ति, अक्षरम् अस्ति। अस्तु, अवगतं वा भगवत् महोदय? आम्, अवगतम्। धन्यवादः। अस्तु, इतोपि संशयाः सन्ति वा? समापयामः वा? अस्तु, समापयामः। श्वः पाठयामि, किन्तु केवलम् इदानीमेव भग्नं कृतम्, अतः चमसः अस्ति, चमसः भग्नः, चमसः भग्नः, चमसः भग्नः, भग्नः, चमसः भग्नः। सुधाखण्डः अस्ति, सुधाखण्डः भग्नः, भग्नः। अस्तु,
घटः अस्ति, घटः भग्नः। घटः भग्नः, उत्तमम्। रामः किं कृतवान् जनकस्य पुरे? जनकस्य पुर्यां शिवधनुर्भङ्गं कृतवान्। उत्तमं, धन्यवादः। अस्तु, सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ॐ शान्ति शान्ति शान्तिः। धन्यवादः, पुनः मिलामः। धन्यवादः। धन्यवादः। धन्यवादः भगिनी। राम राम। भगिनी एकं रिक्वेस्ट् अस्ति।